नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां समेषां मित्राणां स्वागतम् अस्ति। विगते पाठे गृहु गर्हणे इति धातोः विधिलिङ् लकारपर्यन्तं रूपाणि उक्तानि। ततः अग्रे आशीर्लिङ्गम् आरभ्य अवशिष्टानि रूपाणि इदानीम् उच्यन्ते। तथा हि आशीर्लिङ्गि सियुटः वलादित्वात् सियुडागम विशिष्टस्य सुडागम विशिष्टस्य लिङ्गादेशस्य वलाद्यार्धातुकत्वात् इडागमो भवति। स च इडागमः आर्धधातुकस्य वलादेः इति सूत्रेण नित्यं प्राप्तः। तं बाधित्वा स्वरति सूति सूयति धूयूदितो वा इति सूत्रेण धातोः उदित्वात् विकल्पेन भवति। अतः प्रथमम् इडागम पक्षे रूपाणि वक्तव्यानि। तानि सन्ति गर्हिषीष्ट गर्हिषीयास्तां गर्हिषीरन् गर्हिषीष्ठाः गर्हिषीयास्थां गर्हिषीध्वं गर्हिषीध्वम् विकल्पेन धत्व प्रसंगात्। गर्हिषीय गर्हिषीवहि गर्हिषीमहि। इडागम पक्षे एतानि रूपाणि उक्तानि। इडागमा भावे कानि रूपाणि स्युः तत्र ग्रंथकारेण उक्तम्। गर्हिषीष्ट इत्यग्रे घृक्षीष्ट इति रूपम् उक्तम्। इडागमा भावे रूपं भवति घृक्षीष्ट। कथं भवति? इटः अभावे गृह सी स त इति रूपमस्ति। तत्र धातोः पुगन्तलघुपथस्य च इति गुणः प्राप्तः। तन्निषेधार्थं कित्वं वक्तव्यम्। केन सूत्रेण भवति कित्वं? लिङ् सिचावात्मने पदेषु। सूत्रस्य अर्थः स्मर्यते। लिङ् सिचावात्मने पदेषु अस्य सूत्रस्य अर्थः कः? इक् समीपात् धलः परौ झलादि लिङ् आत्मने पद परः सिच्च इत्येतौ कितौ स्तः। कः कित् भवति? झलादिः लिङ् कित् भवति? झलादिः आत्मने पद परः सिच्च किद् भवति? कुत्र भवति? इक् समीपो यो हल् तस्मात् परयोः झलाद्योः लिङ् सिचोः अनेन सूत्रेण कित्वं विधीयते। सूत्रार्थं घटयतु। इक् समीपो यो हल् धातुः अस्ति गृह्। तत्र इक् वर्तते ऋडिकारः। तत् समीपवर्ती हल अस्ति हकारः। तस्मात् परः झलादिः लिङ् वर्तते इड भावे। इट् पक्षे तु अजादिर्भवति। इडागमा भावे सकारादिः अस्ति। सी स त इति लिङ् वर्तते। स लिङ् झलादिः अस्ति। सकारः झल अस्ति। अतः सकारादिः सी स त इति रूपं झलादि अस्ति। अतः तस्य कित् संज्ञा भवति। कस्य? सीस्त इति लिङ्गः कित् संज्ञा भवति। कित्वे सति पुगन्तलघुपधस्य च इति प्राप्तस्य गुणस्य निषेधो भवति। किङ् इति च इत्यनेन। अतः इडागमा भावे गुणो न भवति। गुणाभावे अग्रे ढत्वादिकं कार्यं तथैव
यथा पूर्वम उक्तम हकारस्य ढकारः सगारे परे एकाचो बशो भष झषन्तस्य द्वो इति गकारस्य भष भावेन घकारः ढकारस्य षढोः कहसि इति कुत्वम ढकारस्य कुत्वम ककारः तस्मात् परस्य सियुटः सकारस्य सुटश्च सकारस्य आदेश प्रत्यययोः इति षत्वम षकार योगे तकारस्य ष्टुत्वम एवं प्रकारेण रूपम जातम घृक्षिष्ट। अन्यानि रूपाणि घृक्षीयास्ताम घृक्षीरन् घृक्षिष्ठा घृक्षीयास्थाम घृक्षिध्वम घृक्षीय घृक्षीवहि घृक्षीमहि। एवं आशीर्लिंगी इडागम पक्षेपि रूपाणि उक्तानि इडागमा भावेपि रूपाणि उक्तानि। ततः अग्रे लुङ् लकारे रूपाणि वक्तव्यानि। तत्रापि लुङि चलेः स्थाने इडागम पक्षे सिच भवति सिचः इडागमो भवति धातोः उपधाभूतस्य ऋडिकारस्य गुणो भवति अर आदेशो भवति। वर्ण सम्मेलने सकारस्य षत्वे तकारस्य ष्टुत्वे रूपं भवति अगर्हिष्ठ। अग्रे अगर्हिषाताम् अगर्हिषत अगर्हिष्ठाः अगर्हिषाथाम् अगर्हिध्वम् अगर्हिध्वम् अगर्हिषि अगर्हिष्वहि अगर्हिष्महि। एतानि रूपाणि इडागम पक्षे उक्तानि। इडागमा भावे कीदृशानि रूपाणि भवन्ति इति ज्ञातव्यम्। इडागमा भावे चलेः स्थाने सिच न भवति अपितु चलेः स्थाने प्राप्तं सिजादेशं बाधित्वा कसः आदेशो भवति। तदर्थं सूत्रमस्ति उच्यते ग्रंथकारेण इड भावे शल इगुपधा दनिटः कसः इत्यस्ति सूत्रम्। अनेन सूत्रेण चलेः स्थाने क्सादेशो विधीयते। कुत्र भवति चलेः क्सः उच्यते इगुपधो यः शलन्तः धातुः तस्मात् अनिटश्चलेः क्सादेशः स्यात्। धातुः अत्र कुतो आगतः धातुरेकाचो हलादेः क्रियाशम विहारे यङ् इति सूत्रात्। अतएव अस्माभिरुक्तं धातुः यो धातुः तस्मात्। शलः इति धातोः विशेषणं विशेषणे तदन्त विधि अतः शलः इत्यस्य अर्थः जातः शलन्तः शलन्तो यो धातुः। पुनश्च कीदृशः धातुः इगुपधः इगुपधात् इत्यपि धातोर्विशेषणम्। इगुपधो यो धातुः शलन्तो भवति यश्च इगुपधो भवति। द्वे अपि विशेषणे वर्तेते धातुः शलन्तः इगुपधश्च यो धातुः तस्मात् धातोः परस्य अनिटः सूत्रे अस्ति अनिटः षष्ठ्यन्तं पदम्। अनिटः इति विशेषणं वर्तते चलेः चलेः सिच इति सूत्रात् चलेः इत्यनुवर्तते तस्य विशेषणम् अस्ति अनिटः। अनिटः यः चलिः यस्य चलेः सिजादेशस्य इडागमो न भवति तादृशः यः चलिः तस्य चलेः स्थाने प्राप्तं सिजादेशं बाधित्वा क्सः इति आदेशो भवति। सिचि क्से च भेदः अस्ति। सिच कित् नास्ति अयं क्सः कित् अस्ति। ककारस्य संज्ञा अस्ति
अतः अयं किद् भवति। किंच सिचि सकार मात्रम अवशिष्यते। सिचि अनुबंध लोपे सकारः एव अवशिष्टो भवति। कसे ककारस्य इति संज्ञायां लोपे अकारान्तः स इति अवशिष्यते। अयम् अकारान्तः अस्ति। अयं भेदो वर्तते। सिचः कसस्य च मध्ये भेदद्वयम्। सिच कित् नास्ति, कसः कित् अस्ति। सिचि सकार मात्रम अवशिष्यते, अत्र सकाराकार विशिष्टम रूपम अकारांतम स इति अवशिष्यते। अवगतम्। शल युपधा दनितः कसः इति सूत्रेण शलन्तः इगुपधश्च यो धातुः कः गृह धातुः। हकारः शल वर्तते, अतः गृह धातुः शलन्तः अस्ति। गृह धातौ उपधायां ऋडिकारः इक वर्तते, अतः अयम् इगुपधः अपि अस्ति। इगुपधः शलन्तश्च यो धातुः गृह धातुः, तस्मात् परः यः अनिट् च्लिः तस्य च्लेः स्थाने कसः आदेशो भवति। च्लेः कसादेशे अनुबंध लोपे किं रूपं जातम्, अगृह स त। कसः कित्वात् गृह धातोः उपधायाः प्राप्तस्य उगन्त लघु पदस्य च इति गुणस्य किंग इति च इति निषेधो भवति, गुणो न भवति। ततः धत्वादिकं कार्यं कर्तव्यं। धातोः हकारस्य ओढ इति धत्वं, धात्ववयवस्य गकारस्य भष भावेन घकारः, ककारस्य ढकारस्य षढोः कहसि इति कत्वं, तस्मात् परस्य सिच सस्य सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशः। क श योगे श इति जायते, अतः रूपं संपद्यते अघृक्षतः। अवगतम्। प्रक्रिया स्पष्टा जाता। इडागम पक्षे अगर्हिष्ट इडागमा भावे च्लेः कसादेशे कित्वात् गुणा भावे धत्वादि कार्ये अघृक्षतः। द्विवचने एवमेव अघृक्ष अग्रे आताम् इत्यवस्थायाम् आतो ङितः इति सूत्रेण अतः परस्य ङितः आतामः आकारस्य स्थाने आतो ङितः इति सूत्रेण आदेशः प्राप्तः। तं बाधित्वा कसस्य अकारस्य लोप विधानार्थं सूत्रमस्ति। किमस्ति? कसस्याचि। अर्थः कः? अजादौ तङि कसस्य लोपः स्यात्। अचि इति सप्तम्यन्तं, सप्तम्येक वचनान्तं, अचि इति वर्णवाचकः शब्दः। अचि इति विशेषणम् अस्ति अंगाक्षिप्तस्य प्रत्ययस्य। अंगस्य इति अधिकारः अस्ति। अंगेन प्रत्ययः आक्षिप्यते, यतो हि प्रत्यये परे एव अंग संज्ञा भवति। यस्मात् प्रत्यय विधिस्तदादि प्रत्ययेङ्गम्। अंगस्य प्रत्यय निमित्तकत्वात् अंग संज्ञया आक्षिप्यते प्रत्ययः। तस्य आक्षिप्तस्य प्रत्ययस्य विशेषणं वर्तते अचि इति। तत्र तदन्त विधिं बाधित्वा यस्मिन् विधिस्तदादा वल्ग्रहणे इत्यनेन तदादि विधिर्भवति। अलग्रहणम् अस्ति, सप्तम्यन्तम् अस्ति, अतः तदादि विधिर्भवति। तदादि विधौ सति अर्थो जायते अजादौ प्रत्यये परतः। अजादौ प्रत्यये परतः किं भवति? कसस्य, कसस्य किं भवति? लोपः। घोर लोपो लेटिवा इति सूत्रात् लोपः इति अनुवर्तते। कसस्य लोपो भवति।
स इत्यत्र वर्णद्वयं वर्तते, सकारः अकारश्च, तत्र कस्य वर्णस्य लोपो भवति, समुदायस्य वा लोपो भवति, तत्र परिभाषा प्रयोक्तव्या। अलोन्त्यस्य षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। कसस्य इति षष्ठी निर्दिष्टमस्ति, लोप रूपः आदेशः अस्ति, सः कसस्य अन्त्यस्य अकारस्य भवति। अतः अघ्रिक्ष आताम इत्यत्र कसस्य अकारस्य अजादौ प्रत्यये आतामी परे लोपे सति अघ्रिक्षाताम वर्ण सम्मेलने अघ्रिक्षाताम इति रूपं भवति। अकार लोपानन्तरं तु आतामः आकारस्य यादेशो न भवितुम् अर्हति, यतोहि सः अकारात् परस्य भवति। अतोयेयः इति सूत्रात् तत्र अतः इति अनुवर्तितम् अस्ति। अतः अकारात् परस्य ङितः आकारस्य इ आदेशो भवति इति सूत्रार्थः आतो ङितः इति सूत्रस्य। द्विवचने रूपं जातम् अघ्रिक्षाताम्, बहुवचने अघ्रिक्ष अग्रे झ इति वर्तते। झ इति तु अजादिः नास्ति, अतः तस्मिन् परे कसस्याचि इति सूत्रं न प्रवर्तते। कसस्याचि इति तु अजादौ प्रत्यये परतः प्रवर्तते। झ प्रत्ययः हलादिरस्ति, अतः अकारलोपो न भवति। अकारलोपाभावात् अदन्तात् परः अयं झः वर्तते, अतः परः वर्तते झः। अतः अत्र आत्मने पदेष्वनतः इति सूत्रं न प्रवर्तते। झस्य अदादेशो भवति कुत्र, अनकारात् परस्य, अकार भिन्नात् वर्णात् परस्य झस्य आत्मने पदेषु अदादेशो भवति। आत्मने पदं तु अस्ति, झः अपि अस्ति, परन्तु सः झः अकारात् परः अस्ति। सप्रत्ययावयवः अन्त्यः अकारः अस्ति, अकारात् परत्वात् झस्य अदादेशो न भवति, तर्हि झस्य झोन्तः इति अन्तादेशो भवति। अन्तादेशे कृते रूपं जातम् अघ्रिक्ष अन्त। इदानीम् अघ्रिक्ष इति अन्त्यस्य अकारस्य, अन्त इति अकारस्य, उभयोः अकारस्य अतो गुणे इति पररूपं क्रियताम्। रूपं सिद्धम् अघ्रिक्षन्त। अथवा कसस्याचि इत्यनेन अन्तादेशे सति अजादिः प्रत्ययः अन्त, तस्मिन् परे अकारस्य लोपो वा क्रियताम्। लोपे कृते वर्ण सम्मेलने अघ्रिक्षन्तः इति रूपं सिद्धम्। एवं प्रकारेण लुङि लकारे इडागमा भावे प्रथम पुरुषे त्रिषु वचनेषु रूपाणि जातानि। कानि? अघ्रिक्षत, अघ्रिक्षाताम्, अघ्रिक्षन्त। मध्यम पुरुषे अघ्रिक्षथाः, अघ्रिक्षाथाम्, अघ्रिक्षध्वम्। उत्तम पुरुषे एक वचने इति परे कसस्याचि इति कसस्य अकारस्य लोपे अघ्रिक्षी। द्विवचने महि प्रत्यये परतः वहि प्रत्यये परतः, बहुवचने महि प्रत्यये परतश्च कसस्य अन्त्यस्य अकारस्य दीर्घे अघ्रिक्षावहि, अघ्रिक्षामहि इति रूपाणि जातानि। एवं लृङि लकारे इडागम पक्षे गुणे अगर्हिष्यत, अगर्हिष्येताम्, अगर्हिष्यन्त, अगर्हिष्यथाः, अगर्हिष्येथाम्, अगर्हिष्यध्वम्, अगर्हिष्ये, अगर्हिष्यावहि, अगर्हिष्यामहि। अन्ते लृङि लकारे इडागम पक्षे अगर्हिष्यत, अगर्हिष्येताम्,
अगर्हिष्यन्त अगर्हिष्यथाः अगर्हिष्येथाम् अगर्हिष्यध्वम् अगर्हिष्ये अगर्हिष्यावहि अगर्हिष्यामहि इडागमा भावे अघर्क्ष्यत अघर्क्ष्येताम् अघर्क्ष्यन्त अघर्क्ष्यथाः अघर्क्ष्येथाम् अघर्क्ष्यध्वम् अघर्क्ष्ये अघर्क्ष्यावहि अघर्क्ष्यामहि रूप सिद्धिस्तु यथा लृटि कृता तथैव लिंगी अपि ज्ञातव्या इडागमा भाव पक्षे एवं प्रकारेण गृहु ग्रहणे इति धातोः सर्वेषु लकारेषु रूपाणि साधितानि अपि निगदितानि अपि अग्रे ग्लह च इति धातुरस्ति एतस्य धातोः रूपाणि किम् अग्रिमे पाठे वक्तव्यानि भवतु अत्रैव पाठविरामः स्यात् ओम शांति शांति शांति।